ओम हरिः ओम स्वस्ति न इन्द्रो वृतसर्वाः स्वस्ति न पूषा वसवेदाः स्वस्ति नस्तार्क्ष्यो हर्षनेमिः स्वस्ति नो बृहस्पतिर्दधातु बृहदस्वामर्ता कृष्णमातरः शुभं यावानो विदधे कुजगमयः अग्निजुवा मनवासो रचक्षसो विश्वे नो देवावसागमन्यः ओम भद्रं कर्णेभिः शृणुयाम देवा भद्रं पश्येमाक्षभिदः श्रीरङ्गे तुष्टवगुं सस्तनो विरसेमयि देवहितं यदायु शतभिन्न शरदो अन्त्यदेवा यत्र न सग्राचरसन्तनो नाम पुत्रासो यत्र पितरो भवन्ति मानो मध्यारेर्हतायुर्गन्तो अदितिदोरदितिरन्तरिक्षमदिति माता सपिता सपुत्रः विश्वे देवाः अदितिपञ्चजनाः अदितिजातमजनित्वं महा ॐ द्योः शान्तिरन्तर्गं शान्तिः पृथिवी शान्तिरापा शान्तिः रोगदया शान्तिः वनस्पतया शान्ति विश्वे देवाः शान्ति ब्रह्म शान्ति सर्वगुं शान्ति शान्तिरेव शान्ति शामा शान्तिरेधि यतो यतः समीयसे ततो नो अभयं कुरु सन्न कुरु प्रजाभ्यो भयन्ना पशुभ्यः गणानां त्वा गणपतिं गवामहे प्रियाणां त्वा प्रियपतिं गवामहे निधीनां त्वा निधिपतिं गवामहे वशो ममाहमजानि कृपतं मातमजासि कृपदं मः नमो गणेभ्यो गणपतिभ्यो नमो नमो भ्रातेभ्यो भ्रातपतिभ्यो नमो नमः घृतसेव्या घृतपितृभ्यो विरूपेभ्यो न विश्वरूपेभ्यो नमो नमः।